उत्तमम्। अस्ति अस्ति अमन्तानां बुद्धिनिषेधः उच्यते। वार्तिकं नास्ति, उत्तरकृजन्ते आगच्छति अथवा दशकन्यामेव आगच्छति। दशकन्यामेव अस्य नाम व्याख्यानं भवति, तस्य पुनः स्मारणम् उत्तरकृजन्ते आगच्छति। प्रायः अत्र कौमुदीमूले अपि वचि वचि इत्यनेन आरभ्यते सूत्रम्। अनन्ताश्च इति अन्ते वर्तते, वचि इति आरभ्यते। वचि अनन्ताश्च अनन्ताश्च इत्यन्ते भवति, नाम अनन्तानां वृत्तिर्न भवति इति निषेधः। अतः शमकः दमकः अत्रैव अस्माकं नाम व्यस्तनपाठेपि वयं दृष्टवन्तः। नौदार्थोपदेशस्य मान्तस्य अनाचने इति तत्र तत् सूत्रं दृष्टवन्तः वयं अस्माभिः दृष्टमस्ति, परन्तु अस्मिन्नेव सन्दर्भे अन्यत्रापि अस्ति, अमन्तानां न भवति इति। एवं धातूनां अनाचनैः इत्यस्ति। अहं पुनः स्मृत्वा वदामि, अत्रापि आगच्छति, दशकन्यामपि आगच्छति तस्य बहुवारं। तर्हि अनभ्यासे विषमविद्या इति उच्यते। तदेव वस्तुतः अहं भवतां पाठः अस्ति इति कृत्वा एव इदं पश्यामि, अन्यथा इदं प्रायः न पश्यामि इत्युक्ते मम अन्यत्र आसक्तिः भवति, अन्यानि कार्याणि भवन्ति। वस्तुतः अहं केवलं भवतां पाठनम् अस्ति इति कृत्वा एव इदं पश्यामि। भवताम् इत्युक्ते यां कक्षाम् अहं स्वीकरोमि पृथक्, तासां कृते एव अहं पुनः पठामि, अन्यथा इदं न पश्यामि एव। धातुस्वरः सामान्यतया उदात्तस्वरः एव भवति सर्वेषां धातूनां। प्रत्यय अनन्तरं प्रत्यय संयोगेन पुनः स्वरभेदः भवति।
एवं वयं पश्यामः भवतु वयम् अत्र पश्यामः गतकक्षायाम् अस्माकं कश्चन विचारः आसीत् प्रवृत्तः आसीत् प्रायः सः विचारः सम्पूर्णतया न कृतः इति मन्ये न स्मर्यते पुनः प्रश्नाः उत्पन्नाः तदनन्तरम् अस्माकं कृष्णमहेशमहोदयैः कश्चन प्रश्नः पृष्टः अतः तत् एकवारं पश्यामः एकवारं प्रार्थनीय वयम् कृष्णमेश महोदय भवन्तः पुनः तं प्रश्नम् एकवारं वदन्ति वा भवतां प्रश्नः कः कथितश्चासर्वविभक्तिः इत्यस्य अर्थः असर्वविभक्तिः तद्धितान्तः शब्दः अव्ययमिति संज्ञां लभते इति सूत्रार्थः अस्मिन् सूत्रार्थे नाम एकवचनस्य एवं द्विवचनस्य बहुवचनस्य च सम्बन्धः कः इति वा भवतां प्रश्नः तद्धिते तथा किमपि नास्ति असर्वविभक्तिः इत्युक्ते तत्र न सर्वा विभक्तिः यस्य सः असर्वविभक्तिः इति विग्रहः न सर्वा विभक्तिः यस्य सः असर्वविभक्तिः यस्य इत्यनेन सम्बन्धसामान्यतया बहुव्रीहिः तद्धितः अन्यपदार्थः अन्यपदार्थः तद्धितः अतः पुंसि उच्यते यस्य तद्धितस्य सर्वा विभक्तिः न भवति सः तद्धितः असर्वविभक्तिः इदानीम् अत्र सूत्रं किमस्ति तद्धितः असर्वविभक्तिः तद्धितः अव्ययम् असर्वविभक्तिः तद्धितश्च अव्ययम् इति संज्ञां लभते इति सूत्रार्थः असर्वविभक्तिः इति तद्धितस्य विशेषणं तद्धितः अव्ययम् इति संज्ञा लभते अतः तद्धितः इत्युक्ते तद्धितपदेन तद्धितान्तं गृह्यते यतः असर्वविभक्तिः तद्धितः इति यदा विशेषणम् उच्यते असर्वविभक्तिः इति तद्धितस्य विशेषणम् इति यदा उच्यते तदा असर्वविभक्तिपदसामर्थ्यात् अत्र तद्धित इत्यस्य तद्धितान्तं नाम गृह्यते इति वक्तव्यम् अतः केवलः तद्धितः असर्वविभक्तिः सर्वोऽपि तद्धितः असर्वविभक्तिरेव यतः कस्यापि तद्धितस्य सर्वविभक्तित्वं नास्ति
अतः असर्वविभक्तिः तद्धितान्तः तद्धितान्तश्च अव्ययमिति संज्ञां लभते इत्युक्तम्। इदानीं यस्य तद्धितस्य अर्थः अस्माभिः कथं बहुव्रीहिणा वक्तव्यः इत्युक्ते यस्य तद्धितस्य सर्वा विभक्तिः न भवति सः तद्धितः असर्वविभक्तिः तद्धितः इति वक्तव्यम्। यस्य तद्धितस्य सर्वा विभक्तिः न भवति तद्धितस्य सर्वा विभक्तिः न भवति इत्यत्र विचारः। सर्वा विभक्तिः निमित्तत्वेन न भवति इति वा अथवा सर्वा विभक्तिः तद्धितान्तात् नोत्पद्यते वा इति पक्षद्वयम् अत्र वर्तते। तद्धितान्तस्य सर्वा विभक्तिः न भवति इति वयं यदा वदामः तदा पक्षद्वयस्य स्थितिः। तद्धितोत्पत्तये सर्वविभक्तिः निमित्तत्वेन न भवेत् इति वा अथवा तद्धितोत्पत्त्यनन्तरं सर्वा विभक्तिः न भवति इति वा पक्षद्वयं तदनन्तरम् इदानीं तस्मात् पूर्वमेव इदानीम् अव्ययसंज्ञा कस्य उक्ता असर्वविभक्तेः तद्धितस्य उक्ता। तद्धितः इत्युक्ते वयं नाम विशेषणं स्वीकृत्य तद्धितान्तमपि स्वीकृतवन्तः पर्याप्तं भवतु। इदानीं असर्वविभक्तेः तद्धितान्तस्य शब्दस्य अव्ययमिति संज्ञा भवति इत्युक्तम्। इदानीम् असर्वविभक्तेः तद्धितस्य इत्यत्र विग्रहः कथम् इत्युक्ते यस्य तद्धितस्य सर्वा विभक्तिर्न भवति तद्धितस्य विभक्त्या साकं सम्बन्धः द्विधा वर्तते। तद्धितोत्पत्तिपूर्वं तद्धितोत्पत्त्यनन्तरं च तद्धितप्रत्ययस्य शब्देन साकं सम्बन्धः वर्तते। तद्धितोत्पत्तेः पूर्वं कथम् इत्युक्ते इदानीं तस्यापत्यम् इत्यत्र तस्य इति काञ्चित् विभक्तिं निमित्तीकृत्यैव अनादिप्रत्ययः भवति। अनिप्रत्यय उत्पत्त्यनन्तरं पुनः ज्ञाप्रातिपदिकात् इति अधिकारेण सौर्यसमसूत्रं प्रवर्तता न परन्तु इदानीं तद्धितस्य विभक्त्या च सम्बन्धः द्विधा अस्ति। कथम् इत्युक्ते तद्धितोत्पत्तये निमित्तत्वेन विभक्तेः सम्बन्धः तद्धितोत्पत्त्यनन्तरं पुनः विभक्तेः सम्बन्धः द्विधा अस्ति। असर्वविभक्तेः तद्धितस्य तद्धितान्तस्य इत्युक्ते विभक्तेः तद्धितस्य च एवं सम्बन्धद्वयमस्ति। तृतीयः सम्बन्धः नास्ति। तद्धितोत्पत्तये निमित्तभूता विभक्तिः अथवा तद्धितोत्पत्त्यनन्तरं जायमाना विभक्तिः इति पक्षद्वयम् अस्ति। तथा इदानीं यतः अत्र तद्धितस्य असर्वविभक्तिः इति बहुव्रीहिः स्वीकृतः बहुव्रीहौ च षष्टिगद्धितबहुव्रीहिः अस्माभिः आश्रितः। इदानीं षष्ट्याश्च सम्बन्धः उच्यते स च सम्बन्धः किं स्वरूपः इति तु न ज्ञातं। सूत्रकारैः स्पष्टतया नोक्तं। षष्ट्याश्च षष्टिशेषे इत्यनेन सम्बन्धसामान्ये षष्टिः भवति इति तु ज्ञायते। इदानीं च प्रकृते षष्टिः अस्ति यस्य तद्धितस्य सर्वा विभक्तिर्न भवति इति अस्माभिः उक्तम्। यस्य तद्धितस्य सर्वा विभक्तिर्न भवति इति इदानीं यस्य इति षष्टिः। इदानीम् अस्याश्च षष्ट्याः सम्बन्धः अर्थः कः सः सम्बन्धः इत्युक्ते सूत्र अक्षरैस्तु सम्बन्धः न ज्ञातः। स च सम्बन्धः द्विधा भवति सम्भवति। कथम् इत्युक्ते तद्धितोत्पत्तेः पूर्वं तद्धितोत्पत्त्यनन्तरम् इदानीं द्विधा सम्बन्धः अस्ति। ज्ञातं खलु वयं केवलम् अत्र विद्यमानपदं दृष्ट्वा एवं चिन्तयामः। अस्य समाधानं तु गन्तव्यम्। असर्वविभक्तिः तस्य इत्यत्र षष्टिविभक्तिः अस्ति वा न वा? षष्टि तस्यापत्यं तेन दृष्टं नाम तेन दृष्टं तेन प्रोक्तं तप्तन्यास्त्रल् इत्यत्र सर्वत्रापि तद्धिताधिकारे निमित्तत्वेन तद्विभक्तेः सन्ति। तद्धिताधिकारे विभक्तेः निमित्तत्वेन सन्ति। एवं तद्धितान्तस्य प्रातिपदिकसंज्ञाम् आश्रित्य पुनः ज्ञाप्रातिपदिकादित्य इति सूत्रेण तद्धितोत्पत्त्यनन्तरं पुनः विभक्तेः सम्बन्धः भवति।
एवञ्च विभक्तेः तद्धितस्य च सम्बन्धद्वयं सम्भवति। तदेव इदानीं तदेव चिन्तनम् अस्माभिः कर्तव्यम्। इदानीं निमित्तत्वेन विभक्तीनां सम्बन्धः अभिमतः वा, तद्धितोत्पत्तेः निमित्तत्वेन विभक्तीनां सम्बन्धः अभिमतः वा, अथवा तद्धितोत्पत्त्यनन्तरं विभक्तीनाम् असर्गविभक्तित्वं वा इति पक्षद्वयं स्थितम्। यतः विभक्तेः तद्धितस्य च पक्षद्वयमेव सम्भवति, तृतीयः सम्बन्धः नास्ति, सम्बन्धद्वयमेव सम्भवति विभक्तेः तद्धितस्य च। इदानीम् अत्र असर्गविभक्तिः तद्धितः इत्युक्तं, तत्र असर्गविभक्तौ विभक्तिपदस्य षष्ट्या अर्थः उक्तः, तस्य च तद्धितस्य विशेषणत्वेन अन्वयः कृतः। एवञ्च इदानीं विभक्तेः तद्धितस्य च कश्चन सम्बन्धः वक्तव्यः। इदानीं कः सः सम्बन्धः इत्युक्ते सम्बन्धद्वयं पाणिन्योक्तसूत्रैः ज्ञायते। एकः सम्बन्धः निमित्तभूतः, नाम यां विभक्तिं निमित्तीकृत्य तद्धितोत्पत्तिः भवति, तादृशः एकः सम्बन्धः नाम विभक्तिनिमित्तकः सम्बन्धः। द्वितीयसम्बन्धः कः इत्युक्ते तद्धितनिमित्तिका विभक्तिः। विभक्तिनिमित्तकः तद्धितः, तद्धितनिमित्तिका विभक्तिः इति सम्बन्धद्वयमस्ति आगतमित्युक्ते पाणिनीनां सूत्ररचनया एवंविधसम्बन्धद्वयस्यैव प्रतीतिः अस्ति। तृतीयसम्बन्धः न दृश्यते, न ज्ञायते विभक्तेः तद्धितस्य च। इदानीं विभक्तिनिमित्तकः तद्धितः इति यदा वदामः तदा कश्चन दोषः, तस्यापत्यम् इत्यादीनां सर्वेषामपि अव्ययसंज्ञा स्यात्। असर्वविभक्तिः तद्धितः इत्युक्ते तस्यापत्यम् इत्यत्र केवलं षष्ठीविभक्तिरेव अस्ति, अन्या विभक्तिर्नास्ति। अतः तस्यापत्यम् इत्यादीनि सर्वाण्यपि असर्वविभक्तिकानि भविष्यन्ति। अतः सर्वेषां दाक्षी इत्यादीनां सर्वेषाम् अव्ययसंज्ञा स्यात् इति एका शङ्का। इदानीं ये प्रत्ययाः इत्युक्ते तद्धितप्रत्ययाः इति वक्तव्यं। ये तद्धितप्रत्ययाः असर्वविभक्तिकाः ते अव्ययसंज्ञां लभन्ते। इदानीं ये तद्धितप्रत्ययः, इदानीम् अन् प्रत्ययः अन्निति तद्धितप्रत्ययः अपत्यार्थे उक्तः असर्गविभक्तिरेव। यतः अन् अपत्यार्थे षष्ठ्यन्तात् षष्ठीसमर्थादेव प्रत्ययः भवति। अपत्यार्थे द्वितीयासमर्थात् वा तृतीयासमर्थात् वा पञ्चमीसमर्थात् वा सप्तमीसमर्थात् वा प्रत्ययः नास्ति, केवलं षष्ठीसमर्थादेव प्रत्ययः अस्ति। केवलं षष्ठीसमर्थादेव प्रत्ययः अस्ति इति कृत्वा अपत्यार्थे विहितः अन्नित्यादिः प्रत्ययः असर्गविभक्तिः तद्धितः। अतः अस्य असर्गविभक्तिकस्य अनादेः अपि अव्ययसंज्ञा स्यात्। अव्ययसंज्ञायां बहवः दोषाः, अतः अयं पक्षः न स्वीकर्तव्यः। अस्य ज्ञापकमपि वयं कालान्तरे वदिष्यामः, किमर्थमेव न स्वीकर्तव्यमिति। अतः द्वितीयसम्बन्धः अस्माभिः आचर्यते। कः द्वितीयसम्बन्धः इत्युक्ते नाम तद्धितप्रत्ययनिमित्तकः निमित्तिका विभक्तिः। तद्धितप्रत्ययनिमित्तिका विभक्तिः नाम या च विभक्तिः तद्धितप्रत्ययं निमित्तत्वेन आश्रियते, सा विभक्तिः सर्वा न भवति तर्हि तादृशतद्धितान्तस्य अव्ययमिति संज्ञा भवति इति। इदानीम् अवगतं वा? पक्षद्वयं। इदानीं प्रथमपक्षे बहुत्र अतिव्याप्तिः, अतः प्रथमपक्षः त्यज्यते। इदानीं द्वितीयपक्षः आश्रियते। द्वितीयः पक्षः कः इत्युक्ते यः तद्धितः अथवा यः तद्धितान्तः सर्वस्याः अपि विभक्तेः निमित्तं न भवति, तादृश तद्धितः असर्वविभक्तिः तद्धितः इति वक्तव्यम् इति इदानीं आगतम्। यः तद्धितः कस्याश्चित् विभक्तेः एकस्याः एव विभक्तेः निमित्तं भवति, तादृश
तद्धितान्तः अव्ययमिति संज्ञां लभते असर्वविभक्तिः इत्युक्ते तद् सर्वस्याः निमित्तं न भवति एवं वदामि एकस्याः इत्युच्यते तर्हि साधनं न भासते अतः एवं वदामः यः तद्धितान्तः सर्वस्याः अपि विभक्तेः निमित्तं न भवति तादृश तद्धितान्तः अव्ययमिति संज्ञां लभते इत्यागतम् एवञ्च किं जातं सर्वदा अपि विभक्तिः निमित्तत्वेन या काचित् विभक्तिः निमित्तत्वेन भवेत् इति आगतम् नाम विभक्त्युत्पत्ति नाम कथितोत्पत्त्यनन्तरं सः तद्धितः कस्याश्चित् विभक्तेः निमित्तं भवेत् इति आगतम् सर्वेषाम् एतावत्पर्यन्तं स्पष्टमस्ति खलु तदेव सर्वः अपि तद्धितान्तः कस्याश्चित् यस्याः कस्याश्चित् विभक्तेः निमित्तत्वेन भवेत् इदानीं तस्यापत्यम् इत्यादिषु दशरथस्यापत्यं दक्षस्यापत्यम् इत्यादिषु यः तद्धितः अण्णु इण्णु इत्यादिः तद्धितः तदन्तः दाक्षी अथवा दाक्षी इत्यादि तद्धितान्तः दाक्षी इत्यादि तद्धितान्तः कस्याश्चित् एकत्वादिनिमित्तीकृत्य नाम सु इति विभक्तेर्वा अव् इति विभक्तेर्वा जस् इति विभक्तेर्वा निमित्तमस्ति अवगतं महोदय इदानीं दक्षस्यापत्यम् इति यदा वयं वदामः तदा दक्षस्यापत्यं पुमान् वा स्त्री वा एकः वा अपत्यम् इत्यनेनैव एकत्वं ज्ञायते एवमेव पुमान् इत्युक्ते पुंस्त्वं ज्ञायते स्त्री इत्युक्ते स्त्रीत्वं ज्ञायते एवञ्च सत्त्ववाचिनः इत्युच्यन्ते किमुच्यन्ते सत्त्ववाचिनः इत्युच्यन्ते सत्त्ववाचिनः इमे सर्वेपि सत्त्ववाचिनः इति कृत्वा लिङ्गं भवति नाम संख्या च भवति लिङ्गसंख्ये आश्रित्य सुप्रत्ययः वा औप्रत्ययः वा जस्प्रत्ययः वा उत्पद्यते तेन दाक्षिः दाक्षी दाक्षेयः दाक्षी दाक्ष्यो दाक्ष्यः इत्यादि रूपाणि सिद्ध्यन्ति इदं स्थितम् अत्र कुत्रापि प्रश्नः नास्ति परन्तु क्वचित् विभक्तिरेव न भवति दाक्षिः इत्यादिषु विद्यमानतद्धितान्तः सर्वविभक्तेः निमित्तमस्ति इति कृत्वा सर्वविभक्तेः निमित्तमस्ति इति कृत्वा तस्य अव्ययसंज्ञा नास्ति इदानीं पूर्वम् अव्ययसंज्ञा आपादिता इदानीम् अव्ययसंज्ञा नास्ति यतः इदानीं दाक्षी इति सर्वविभक्तिः जातः तद्धितः दाक्षी इति इञ्प्रत्ययान्ततद्धितः सर्वविभक्तिः जातः इति कृत्वा दाक्षी इत्यादेः अव्ययसंज्ञा नास्ति दाक्षी इत्यादेः पूर्वं कुत्र तस्य प्रथमपक्षे कथम् आपादनं कृतं तस्यापत्यं तस्य इत्यत्र नियततया षष्ठीविभक्तिरेव अस्ति इति कृत्वा केवलं षष्ठी एवं षष्ठीप्रत्ययः एव निमित्तम् इति कृत्वा विभक्त्यन्तरस्य अनाश्रयणात् असर्वविभक्तिः इञ् जातः तदा तस्मिन् पक्षे अतः तादृशतद्धितान्तस्य आपादनम् उपपन्नं जातम् इदानीं सः दोषः वारितः कथं वारितः इत्युक्ते दाक्षी इति तद्धितान्तः शब्दः सर्वस्याः अपि विभक्तेः निमित्तत्वेन आश्रितः अतः दाक्षी इति तद्धितान्तः सर्वविभक्तिरेव जातः असर्वविभक्तिर्न जातः इति कृत्वा अस्य अव्ययसंज्ञा प्राप्तिरेव नास्ति इति समाधानम् अत्र सुस्थम् अत्र सम्पन्नम् अत्र कष्टं नास्ति परन्तु एवम् उदाहरणं पश्यामः इदं प्रत्युदाहरणं दाक्षिः इत्यादिकं प्रत्युदाहरणं तत्र अत्र इत्यादिकम् उदाहरणं तत्र अत्र इत्यादिषु केवलं सप्तमी प्रत्ययः सप्तमीं निमित्तीकृत्य प्रत्ययः आगतः पुनः तत्र सप्तमीम् आश्रित्य नाम प्रत्ययः भवति तत्रापि एकत्वादिकम् अस्ति इति कृत्वा प्रत्ययः भवति
परन्तु स च प्रत्ययः सर्वोऽपि प्रत्ययः न भवति। नाम विभक्तिः काचित् विभक्तिः भवति, न तु सर्वापि विभक्तिः। नाम प्रथमा विभक्तिमाश्रित्य सप्तमीपर्यन्तं सर्वाः विभक्तयः न भवन्ति। कः प्रत्ययः भवति इति अन्ते सिद्धान्ते वयं ज्ञास्यामः। तत्र इत्यादि तद्सिद्धान्तः, असर्वविभक्तिः तद्सिद्धान्तः। अतः तत्र तथा इत्यादीना अभ्यसौम्या सिद्धा। अतः तस्मात् परस्य सुप्रत्ययस्य अव्याधात्तुपः इत्यनेन सुप्रत्ययस्य लुगपि सिद्धः। इदानीम् अत्रापि दोषः नास्ति, एवं पूर्वमुक्त दाक्टिली इत्यत्रापि दोषः नास्ति, परन्तु क्वचित् दोषः अस्ति। कुत्र इत्युक्ते विना नाना इत्यादिषु दोषः अस्ति। विना नाना इत्यादिषु का स्थितिः भवति इत्युक्ते, नाम विनयभ्यां केवलाभ्यां नसः इत्यनेन, नाम विनयभ्यां नानायो नसः इदं सूत्रम्। विनयभ्यां वि न इत्येताभ्याम् अव्ययाभ्यां नानायो न इति प्रत्ययः नान्य इति प्रत्ययः यथासङ्ख्यं भवतः। कदा इत्युक्ते नसः इत्यर्थे। नसः इत्युक्ते नाम पृथक्त्वे इत्यर्थः। नसः पृथक्त्वम् इत्यर्थे। वि इत्यस्मात् न प्रत्ययः, नञ् इत्यस्मात् अव्ययात् नान्यो प्रत्ययः भवति इति तेन सूत्रेण उच्यते। इदानीम् एवञ्च नानान्यो प्रत्ययावपि तद्धिताधिकारे उक्ताविति कृत्वा इदानीम् एतयोरपि इदानीं तद्धितसंज्ञा अस्ति। तद्धितसंज्ञायाम् आश्रित्य वि न इत्यस्य तद्धितान्तस्य अत्र अव्ययसंज्ञा कर्तव्या। इदानीम् अव्ययसंज्ञा कर्तव्या इत्युक्ते किं पूर्वमुक्तं, यस्याः यस्य तद्धितान्तस्य सर्वाः अपि विभक्तयः नोत्पद्यन्ते। नाम सर्वाः अपि विभक्तयः इत्युक्ते एकत्वादिकं नाम द्वेभ्यः द्विवचने एकवचने बहुषु बहुवचनम् इत्यादि सूत्र किमुच्यते, इत्यादीनां साकल्येन अन्वयं यदा वदामः एकत्वादिषु अर्थेषु एकवचनानि प्रत्ययाः भवन्ति तत्र वक्तव्यम्। इदानीं प्रकृते विना इत्यादिषु नाम कस्यापि विभक्तेः उत्पत्तिः न भवति। यतः विना इत्यादिषु एकत्वं नास्ति, द्वित्वं नास्ति, बहुत्वमपि नास्ति, कर्मत्वं नास्ति, नाम किमपि नास्ति विना इत्यादिषु। अतः विना इत्यादिना कर्मादीनाम् अभावात् एवं एकत्वादीनां च अभावात् लिङ्गस्यापि अभावात् इदानीं विना इत्यादीनां कः प्रत्ययः भवति। इदानीं तद् अव्ययसंज्ञा कथं भवति, अव्ययसंज्ञा कथञ्चित् भवतु नाम प्रत्ययः कथं भवति, इदं पदं कथं भवति इति पुनः प्रश्नः आशङ्कितः। तदा किं समाहितमित्युक्ते द्वेकयोर्द्विवचने एकवचने बहुषु बहुवचनमिति सूत्रद्वयमस्ति खलु। इदं सूत्रद्वयं मास्तु, अस्मिन् स्थाने एकवचनं द्विबह्वोर्बहुवचनं द्विबह्वोः द्विबहुवचने इति वदामः इति ज्ञासः कृतः। एकवचनं नाम नाम सर्वदापि एकवचनसंज्ञकः प्रत्ययः भवति। सर्वदापि एकवचनसंज्ञकः प्रत्ययः भवति। इदं प्रथमं सूत्रम्। न लुप्यते, कुत्र लुप्यते, लोपः कुत्र भवति। लोपः क्रियते तदिदानीम् अत्र प्रथमं प्रत्ययः प्राप्तव्यः खलु। प्राप्तस्य प्रवृत्तस्य प्रत्ययस्य लोपः क्रियते तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रसहकारेण पदत्वमस्ति इति वयं वक्तुं शक्नुमः। इदानीं विना इत्यादिषु सुबुत्पत्तिरेव नास्ति, सुबुत्पत्तिरेव नास्ति इति कृत्वा अत्र भवताम् आशयः सुबुत्पत्ति अस्तु परन्तु बहुवचनप्रत्ययः अस्तु इति वा। तदेव कथं सिद्ध्यति इति परिचयः। सत्यं तत् कथं सिद्ध्यति इति उपपाद्यते।
कस्याः अपि विभक्तेः अप्राप्त्य अत्र विना इत्यादीनां पदत्वं न सिद्ध्यति इति कृत्वा दोषः। इदानीं तस्य समाधानम् उच्यते। कथम् उच्यते इत्युक्ते नाम सूत्रन्यासेन उच्यते। एकयोर्द्विवचने एकवचने बहुषु बहुवचनम् इति सूत्रद्वयस्थाने एकवचनं द्विबह्वोः द्विवचन बहुवचने इति सूत्रद्वयं क्रियताम्। इदानीम् एकवचनम् इति सूत्रस्य अर्थः कः इत्युक्ते सर्वदापि प्रातिपदिकात् एकवचनप्रत्ययः भविष्यति। कर्मत्वम् अस्ति वा नास्ति वा, एकत्वम् अस्ति वा नास्ति वा इदानीं विचारः नास्ति। इदं प्रातिपदिकसंज्ञकं सम्पन्नं तर्हि तस्मात् प्रातिपदिकात् एकवचनसंज्ञकः प्रत्ययः करिष्यते। कर्मत्वादिषु आस्थितेष्वपि वस्तुतः नाम समूहनीयेन कर्मणि द्वितीया द्वेकयोर्द्विवचने एकबहुवचने द्वेकयोर्द्विवचने एकवचने स्वसुमोच्छष्टाभ्यां ज्ञाप्रातिपदिकात् इत्येतानि सर्वाणि सूत्राणि समाकलय्य प्रत्ययः कर्तव्यः। तथा नाम प्रत्ययः कर्तव्यः। इदानीं तदा यदा वयं वदामः राम इत्यस्मात् प्रातिपदिकसंज्ञकात् कर्मत्वरूपार्थे एकवचनसंज्ञकः प्रत्ययः क्षम्यताम् अम् इति एकवचनसंज्ञकः अम् इति प्रत्ययः स्वोजसमूढिसूत्रेण क्रियते इति महावाक्येन अस्माभिः वक्तव्यम्। तदा किं जातं सर्वदा अमादीनाम् उत्पत्तये कर्मत्वं निमित्तत्वेन अपेक्षितं। कर्मत्वं निमित्तत्वेन अपेक्षितं एकवचन नाम द्वित्वं बहुत्वं च निमित्तत्वेन अपेक्षितम्। इदानीं विना इत्यादीनां कर्मत्वादीन्यपि न सन्ति, एवं एकत्वादीकमपि नास्ति। अतः अत्र एतत् विना इत्यादीनां प्रत्ययसिद्ध्यर्थं कर्मत्वादीनि यत्र न सन्ति एकत्वादिकं च यत्र नास्ति तत्र प्रत्ययसिद्ध्यर्थम् एकवचनम् इति सूत्रं क्रियते। इदानीम् एकवचनमित्यनेन एकवचनसंज्ञकः प्रत्ययः भविष्यति। सर्वदा कदा इत्युक्ते द्वेकयोर्द्विवचने एकवचने इति सूत्रस्थाने एकवचनम् इदानीं न्यासः। एतस्य कथनस्य न्यासः इति उच्यते। सूत्रं तु पाणिनीनां द्वेकयोर्द्विवचने एकवचने बहुषु बहुवचने इत्येव अस्ति, परन्तु अत्र दोषः अस्ति इति कृत्वा एतद् दोषवारणाय द्वेकयोर्द्विवचने एकवचने बहुषु बहुवचनम् इति सूत्रद्वयस्थाने एकवचनं द्विबह्वोः द्विबहुवचने इति सूत्रम् उच्यते। इदानीम् एकवचनमिति प्रथमसूत्रेण किं क्रियते? कर्मादिषु सत्सु असत्सु एकत्वादिषु सत्सु असत्सु एकवचनप्रत्ययः भविष्यति उत्सर्गतया सामान्यतया डिफाल्ट्। यः नाम प्रातिपदिकसंज्ञकः अस्ति तस्मात् सर्वस्मादपि एकवचनप्रत्ययः भविष्यति। इदमेव सूत्रम् एकवचनमित्येव। अतः किमुच्यते मया किमुक्तम् अत्र तद्धितश्चासर्वविभक्ति अयं विचारः बहुत्र अस्ति, अत्रैव नास्ति। बहुषु बहुवचनम् इति सूत्रे किञ्चित् अस्ति, अत्र अस्ति, एवं बहुत्रापि अयं विचारः अस्ति। एतत् किमुच्यते तदेव अस्माकं भाष्यं यथोत्तरं मुनीनां प्रामाण्यम् इति वयं किमर्थं वदामः इत्युक्ते एवंविध नाम विचाराः भाष्यकारैः कृताः इति कृत्वा एव वदामः। यथोत्तरं मुनीनां प्रामाण्यम् इति कथनस्य एतादृशस्थितिरेव बीजम्। एवञ्च इदानीम् एकवचनम् इत्यनेन उत्सर्गतया सर्वेषु अर्थेषु एकवचनप्रत्ययः क्रियते। इदानीं कश्चन दोषः। कः दोषः? रामौ इत्यत्र यत्र द्वित्वमस्ति तत्रापि एकवचनप्रत्ययः प्राप्नोति इत्युक्ते अपवादसूत्रं द्विबह्वोः द्विवचनबहुवचने इति सूत्रेण एकवचनस्य बाधः क्रियते। अतः रामौ इत्यादिषु दोषः नास्ति। यत्र एकत्वं कर्मत्वम् अस्ति तत्र प्रत्ययः सिद्ध्यत्येव। एवं यत्र एकवचन बहुवचन प्रत्ययः यत्र एकत्वादि अर्थः कर्मत्वादिकं च नास्ति तदापि उत्सर्गतया सुप्रत्ययः क्रियते, पदत्वं च सिद्ध्यति। एतत् सर्वं बुद्धौ कृत्वा अत्र दीक्षितैः औत्सर्गिकम् एकवचनम् इत्युक्तम्। औत्सर्गिकम् इत्युक्ते इदं सर्वं वक्तव्यम्।
न न तथा न वक्तुं वक्तुं शक्यते तदेव मया लघुसिद्धान्तकौमुदी कक्षायाम् उक्तं प्रायः समासकक्षायामपि उक्तं स्यात् वयं रूप यमपि यत्किञ्चित् वा रूपं वयं वक्तुं यतेमहि तदा तस्य अवधिर्न भवति वयं यावत् शक्ति तत् एलास्टिक् वत् वयं तत् नाम किं दीर्घीकर्तुं शक्नुमः इदं सम्पन्नम् इति नास्ति तत् कदापि नाम अन्तं न भवति एवं गच्छति एव भवति सर्वैः अवगतमिति मन्ये वस्तुतः अयं विचारः उत्तमः विचारः परन्तु जटिलश्च विचारः वस्तुतः इमे विचाराः कौमुद्यां वा अथवा अन्यत्र ग्रन्थेषु न सन्ति भाष्ये सन्ति एवं लघुशब्देन्दुशेखरे एवं नाम किमुच्यते नाम प्रौढग्रन्थेषु सन्ति सामान्यतया इमे विचाराः न चर्च्यन्ते न न न तदेव कौमुदी महिमा कौमुदी इत्युक्ते किं सिद्धान्तकौमुदी इत्युक्ते सामान्यतया नामक्रियते वा दीक्षितैः वैयाकरणसिद्धान्तकौमुदी इत्युक्ते सिद्धान्तः अत्र उच्यन्ते अत्र सिद्धान्तः इत्युक्ते एवं विधः एव सिद्धान्तः भवति अनालोचितः कश्चित् सिद्धान्तः इति वयं वक्तुं शक्नुमः वा सः सिद्धान्तः तस्य सिद्धः न तु शास्त्रे शास्त्रीपादैः साधितः सिद्धान्तः इत्युक्ते सर्वेषामपि अनुकूलः सर्वेषां शास्त्रज्ञानाम् अनुकूलः अन्ते सिद्धः सः सिद्धान्तः तादृशसिद्धान्तानाम् इयं कौमुदी इत्युक्ते एतदेवमेव भवति एतदेवं भवति चेदेव इदं कौमुदी इत्येन वयं वक्तुं शक्नुमः वस्तुतः अत्र इतोपि महान् विचारः अस्ति अहं भवतां स्पष्टतायै किञ्चित् सङ्कोचं कृत्वा एवम् उक्तवान् एतदेकवारं लेखनेन नागच्छति एतत् बहुवारं लेखनीयं वक्तव्यं बहुवारं लेखनीयं वक्तव्यं श्रोतव्यं बहुवारं कर्तव्यम् अन्यथा वयं पठित्वा पुनः त्यजामः वस्तुतः अयं विचारः मया कदा पठितः इत्युक्ते मम व्याकरणमहापरीक्षासमये पठितः व्याकरणमहापरीक्षासमये कः कीदृशप्रश्नः पृच्छ्यते इति न ज्ञायते तदा अयं विषयः पठितः मां व्याकरणपरीक्षा प्रायः 8 वर्षेभ्यः पूर्वं सम्पन्ना तदनन्तरम् एतत् द्रष्टुं पुनः मम अवसरः नागते एव यतः अहम् अस्मिन् क्षेत्रे आसम् भवतु भवतां कक्ष्यावशात् पुनः अहं दृष्टवान् इति कृत्वा प्रमोदः एव अस्ति तत् सर्वेषां रुचिः तदेव भिन्नरुचिरिः लोकः इति कालिदासेन उच्यते रुचिः कस्य कुत्र भवति इति कथं कः वा वक्तुं शक्नोति रुचिः विलक्षणः कस्यचित् कः किं किं रुचितं भवति इति वयं वक्तुं न शक्नुमः एकं तु तेलुगुभाषायाम् आभाणकम् उच्यते सर्वेषामपि नाम पार्श्वस्थशाकमेव रुचितं भवति इति स्वगृहनिर्मितापेक्षया स्वगृहनिर्मितं तर्हि मातरं किं विनिन्द्य पार्श्वस्थगृहे विद्यमानं शाकादिकं स्वीकृत्य खादामः इत्युच्यते तत् तेलुगुभाषायाम् आभाणकमस्ति सर्वासु भाषासु स्यात् न ज्ञायते पोलिगिण्टि पुल्लकोरु रुचि इति वयं वदामः अस्माकं गृहे निर्मितं तत् न तथा नास्ति आसक्तिः एव कारणं मम अन्यत्र आसक्तिः अस्ति अतः अहम् इदानीं न पश्यामि इति नास्ति यदा कक्ष्यादिकं भवति तदा पश्यामि यदा कक्ष्यादिकं नास्ति तदा न पश्याम्येव वस्तुतः इदं सर्वं चन्द्रशेखरगुरूणामेव अनुग्रहः इति वक्तव्यं यदा ते यदि मां न प्रोत्साहयेयुः तर्हि अहम् इदं सर्वं न पश्याम्येव अन्यदेव करोमि इति मत्वा अहम् अन्यत्र गन्तुं सर्वात्मना गन्तुम् उद्युक्तः परन्तु दैवात् वा बलात् वा गुरूणाम् अनुग्रहेण वा पुनः एवं नाम आकृष्टः
पुनः एवं पलाये भवतु भवन्तः अन्ये केपि किमपि वदन्ति वा भवतां एवं प्रथमं सर्वप्रथमं सर्वैः अवगतं वा केषामपि प्रश्नः अस्ति वा इदमपि प्रष्टव्यम् केषामपि प्रश्नः अस्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति अन्यथा यत्किञ्चित् सूत्रं वा अन्यं कञ्चन विचारं वा कर्तुं शक्नुवन्ति न्यासेऽपि अस्ति वस्तुतः इदं सर्वं भाष्ये लघुशब्देन्दुशेखरे एवं प्रौढमनोरमयाः व्याख्यानानि सन्ति लघुशब्दरत्नं बृहच्छब्दरत्नम् इत्यादि व्याख्यानानि भाष्यं प्रतीभूत्य तत्र तत्र अस्ति तस्मादेव मया इदानीम् उक्तं सर्वम् अयं विचारस्तु बहुत्र अस्ति एकवचनम् उत्सर्गतः करिष्यते इति विचारः बहुत्र अस्ति कथम् उत्सर्गतः एकवचनं सिद्ध्यति इति विचारः अस्माभिः किमर्थम् अस्य अपेक्षा जाता इति वक्तुम् वदन्तु भवन्तः अन्यत् किमपि वदन्तु नूतनं पश्यामः इति वा सूत्रम् तर्हि कृदन्तस्य भवन्तः यत्किञ्चित् सूत्रं वदन्ति वा नूल्तृचो इति वा वदन्तु तर्हि नूल्तृचो इत्यत्र वयं किञ्चित् दृष्टवन्तः उदाहरणान्येव अत्र किमस्ति इत्युक्ते नुल् प्रत्यय तुच् प्रत्यय संयोगेन कथं बहुषु रूपेषु भेदः भवति इति प्रदर्शनमेव अस्ति अत्र सर्वत्रापि नूतनविचारः न क्रियते नूल्तृचो इत्यारभ्य कुत्र इत्युक्ते दरिद्रातेरालोपः इति पर्यन्तं पूर्वं सर्वमपि अन्यत्र उक्तमेव इदानीं कस्मात् नाम तस्माच्च तस्माच्च धातोः नूल्तृचो प्रत्ययो भवतस्तर्हि रूपे कथं नाम भेदः भवति कथं रूपसिद्धिः भवति इति विचारः क्रियते तत्र वयं हनस्तोषिण्णलोः इति दृष्टवन्तः इति मन्ये दायकः इति दृष्टवन्तः अनिटस्तु नियामकः इत्यपि दृष्टवन्तः जनिवध्योश्च नाम जनधातोः जनि प्रादुर्भावः इत्यस्मात् धातोः नुल् प्रत्यये जनकः इति सिद्ध्यति अत्र नुल् प्रत्यये नित्यमाश्रित्य उपधावृत्तिः भवेत् खलु इत्युक्ते जनिवध्योश्च इत्यनेन वृद्धेः निषेधः तु वृद्धिर्न भवति जनकः इत्येव भवति अनन्तरम् अत्र उत्तमं दत्तमस्ति बधकः इति उदाहरणं बधकः इतः पूर्वम् अहम् उक्तवान् समासकक्षे वधधातुः पाणिनीयः नास्ति हनधातोः वधादेशः कृतः क्वचित् प्रत्ययसंयोगेन बहुत्र वधादेशः विहितः वधधातुस्तु धातुपाठे नास्ति अतः अत्र तस्य उच्चारणपूर्वकं प्रदर्शनम् अत्र क्रियते दीक्षितैः वधहिंसायां नाम अयं पाणिनीयः धातुर्नास्ति माधवीयधातुवृत्तौ अन्यत्र च धातुपाठेषु वधधातुः हिंसार्थे पृथक् धातुः अस्ति तस्मात् धातोः नुल् प्रत्यये वधकः इति सिद्ध्यति इत्यत्र उच्यते तत्र बालमनोरमे पश्यन्तु धात्वन्तरं भौवादिकम् अयं वधधातुः पाणिनीयधातुपाठ अनुपलभ्यमानः अन्यत्र उपलभ्यमानश्च तर्हि सः धातुः कस्मिन् गणे अस्माभिः स्वीकर्तव्यः इत्युक्ते वादिगणे एव स्वीकर्तव्यः कथम् इत्युक्ते वादेः आकृतिगणत्वात् सर्वः अपि गणः आकृतिगण इत्येव उच्यते नियतगणः कोऽपि नास्ति धातुपाठे इदं नमस्ते नमस्ते शक्यते परन्तु अन्यैः वैयाकरणैः वधधातुः पृथक् स्वीकृतः धातु एवमस्ति इदानीं वधकः इत्येव रूपम् अस्ति शिष्टलक्ष्यसम्मतं वधक इति रूपम् अस्ति इदानीं वधक इति रूपं कथं सिद्ध्यति नुल् प्रत्यये सति हनधातोः नुल् प्रत्ययः क्रियते
अनुधातोः नुल् प्रत्ययः क्रियते तर्हि घातकः इति रूपं पूर्वमेव प्रदर्शितम्। अत्रैव कौमुदी मूले पश्यन्तु, अनुधातोः अनुस्थो चिह्नलोः इत्यनेन घातकः इति सिद्धम्। इदानीं वधकः इति सिद्धिः कथं भवति? शिष्टप्रयोगे वधक इति शब्दः अस्ति, अस्य सिद्धिश्च कथं भवति? अत्र वार्तिकं वा अन्यत् किमपि भवितव्यं। नुल् प्रत्यये नाम वधादेशः विकल्पेन भवति इति भवितव्यं। तथा सत्येव घातकः वधकः इत्युभयं सिद्ध्यति। No, he's not keeping it in dhatu pata. He is accepting dhata. He is accepting other dhatu pata. No. It is a habit of various commentators. When you see this Mallinatha commentary or any commentary of this Naishadha or any other Sahitya literature, there they show various sutras of different grammarians and all. It's a habit. Because here we have to accept one more Vartika to conclude this Vadaka, to purify this Vadaka. So instead of writing, but this action must be done by Vartikakara or Bhashyakara or by Sutrakara himself. Now no effort is made to observe this Vadaka Rupa. So Dikshita has no no right to write or compose a sutra on his own. So what he tries here, he tries to bring other dhatu which is already accepted by Madhvi Dhatu Vritti and other so many grammarians. So it is only showing what his authenticity of authenticity of Dikshita here. Otherwise, he has to compose one sutra, he has to compile one more Vartika, but there will be so many questions how he is supposed to write one sutra. We cannot accept when Dikshita writes a sutra. वस्तुतः अयं विचारः पूर्वमेव समासप्रकरणे कृतः, परन्तु अत्र दीक्षितैः आश्रितः इति प्रायः तदा न उक्तं। प्रायः भर्मला महोदयः वा अन्याः वा अन्ये वा स्मरेयुः। वधधातोः विषये अस्माभिः बहुवारं चिन्तनं कृतम्। एवम् अनुधातोः वधादेशः इति वा अथवा वध इति पृथगेव धातुर्वा इति। एवम् इदानीम् अत्रापि पश्यन्तु, रमणीयमिदमुक्तं बालमनोरमया। वधधातोः नुल् प्रत्यये सति वधधातोः नुल् वधु उ अधु अक इति आगतम्। इदानीं वधि इति अधुपदः अस्ति इति कृत्वा अत्र अधुपदत्वात् वृद्धिः स्यात् खलु अधोपदयः इत्यनेन इत्युक्ते तस्य समाधानम् उक्तं। जनिवध्योऽस्ति इति वृद्धिनिषेधः। अत्र जनिवध्योऽस्ति इत्यत्र वध इत्युक्तं, सः वधः आदेशः, परन्तु तस्यापि अत्र ग्रहणं कृतं, धातोरपि ग्रहणं कृतं। सर्वैः गृहीतं वा? अनन्तरं अत्र आदेशः एव नास्ति। प्रकृते वधकः इति रूपसिद्धिः अस्माभिः कथं कृतः इत्युक्ते वधः इति पृथक् धातुं स्वीकृत्य कृतः। इदानीम् अत्र आदेशः कोऽपि नास्ति। वधः द्विधा अस्ति। एकः वधः अनुधातोः आदेशत्वेन लब्धः। यदा सः अस्ति इत्युच्यते तदा स्थानिवद्भावः भवति। अस्ति बहुत्र स्थानिवद्भावम् आश्रित्य बहुविलक्षणकार्याणि च अस्माभिः साध्यन्ते। सः एकः। द्वितीयः वधः अत्र पठितः नाम अपाणनीयः कश्चन धातुः। इदानीं जनिवध्योश्च इत्यत्र वध इति आदेशः वा इत्युक्ते आदेशः एव नास्ति। नाम साद्रूप्यात् धातृपि ग्रहीतुं शक्यते इति स्वीकृत्य वधधातोः नुल् प्रत्यये सत्यपि
अत्र वृद्धिनिषेधः साधितः। यदि अत्र वध इत्यनेन आदेशः एव गृह्यते इत्युच्यते तदा अत्र वधकः इति न स्यात्। पुनः धात्वन्तरे आश्रितेऽपि वधकः इति न सिद्ध्येत्। अतः साद्रूप्यात् नाम समानरूपम् उभयोः आदेशस्य धातोश्च अस्ति इति कृत्वा जनिवध्योश्च इत्यत्र वधपदेन धातुरपि ग्राह्यः एव। तेन वधकः इत्यत्रापि वृद्धिनिषेधः सिद्ध्यति इति बालमनोरमायाम् उक्तम्। जनिवध्योश्चेति वृद्धिनिषेधः इति। एवं भवत्येव। अत्र अपेक्षिता यदि अन्यत्रापि अपेक्षते तदा स्वीक्रियते। इदानीं जनिवध्योश्च जनिवध्योश्च इत्यत्र जनिवधि इत्येतयोः धात्वोः इत्येतयोः वृद्धिर्नास्ति इत्येव तस्य अर्थः। इदानीं तत्र धातुरिति वा आदेशे इति वा तत्र किमपि नाधिकरोति। जनि वधु इत्येतयोः उपधायाः वृद्धिर्न भवति इत्येव अर्थः। तत्र जनि इति धातोः वध इति धातोः जनि इत्यादेशस्य वध इत्यादेशस्य इति किमपि नोक्तं। यतः तादृशस्य तस्य अधिकारादिना अलाभात्। अवगतं वा महोदय? यदि जनिवध्योश्च इत्यत्र आदेशः इति अधिक्रियेत तदा आदेशस्यैव ग्रहणं धातोर्ग्रहणं नास्ति इति वक्तुं शक्यते। अथवा धातोः इति वा अधिक्रियेत धातोरेव ग्रहणम् आदेशस्य न ग्रहणम् इति वक्तुं शक्यते। तत्र किमपि नास्ति इति कृत्वा साद्रूप्यम् आश्रित्य यत्किमपि ग्रहीतुं शक्यते। अतः धातोरपि अस्य वधकः इत्यत्र वृद्धिः निषेद्धुं शक्यते। श्नुहिंसायां भवतु। श्रुहिंसायां तत्र रूपमेव नास्ति खलु। जनिवध्योश्च इत्यत्र श्रु इति नास्ति एव। नाम इदानीं श्रुहिंसायाम् इति धातुरस्ति परन्तु तस्य वृद्धिनिषेधाय अत्र किमपि तस्य स्वं रूपं शब्दस्य आशब्दसंज्ञा इत्युक्तं तथा स्वरूपम् इति नापेक्षितं। तदत्र नास्ति इति कृत्वा तस्य न भवति। यदि श्रु इति धातुः अपि अत्र गृहीतः अथवा श्रुधातोः अग्रहणेपि तत् ग्रहणसूचकं वा किमपि अस्ति तदापि भवितुमर्हति। अत्र ग्रहणसूचकमपि नास्ति तदपि न गृहीतम् इति कृत्वा तस्य ग्रहणं न भवत्येव। भवतु। अनन्तरं रथिता रद्धा इत्यत्र रूपसिद्धिः कथं भवति इत्यादिकम् उच्यते। न कौमुदीमूले वधहिंसायां वधकः तदिजपो रचि रन्धकः जम्भकः इत्युक्तं। नाम रन्ध धातोः नुल् प्रत्यये रन्धकः इति सिद्ध्यति। आम् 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 वयमिदम् अग्रिमकक्षायां पश्यामः। भवतां प्रश्नाः सन्ति तर्हि प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रिमकक्षायां मिलिष्यामः। एवं नमो नमः। पूर्वकक्षायां कुत्रापि तथा नास्ति नास्ति। तत्र दुर्गाभवानी महोदयाभिः कथञ्चित् उक्तं तत्र बीजं किमर्थं न भवति इत्यत्र प्रमाणं नास्ति। परन्तु
भवति तर्हि एकः दोषः अस्ति, तव्यक्तव्यानीर् प्रत्ययः उभौ न स्यात् इति दोषः अस्ति। अमुं दोषम् आश्रित्य ताभिः एवम् उक्तं स्यात्। अग्रिमकक्षायां पश्यामः। अतः तस्यापि किञ्चित् चिन्तनम् अपेक्षितम्। वयम् अग्रिमकक्षा वस्तुतः वासरूपसूत्रं वयम् आजीवनमपि द्रष्टुं शक्नुमः। अग्रिमकक्षायां पश्यामः। नमो नमः। धन्यवादः। హలో మాస్టర్ ఎలా ఉన్నారు?
బాగానే ఉంది అందులో మళ్ళీ ఆన్లైన్ క్లాస్లో మన బతుకు మూవీ అది ఎంత మానేద్దాం అనుకున్నా మానలాపం. పొద్దున్న 2 క్లాసులు, మధ్యాహ్నం 1 క్లాసు, రాత్రి 1 క్లాసు, రోజు 4 క్లాసులు. తమ్ముడి ఆదాయం లేదు, క్షణం తీరిక లేదు అన్నట్టుంది నా బతుకు. అట్లాగే జరుగుతుంది. మీరే చెప్పాలి విశేషాలు. ఎలా ఉంది బాబు? అలవాటు అయిపోయింది అన్నారుగా. అలవాటు అయిపోయినా కావాలి. మన రిజర్వ్ క్యాంపస్ కూడా పెట్టారా? అవునవును, అక్కడెక్కడ ఇన్స్టాగ్రామ్లో అక్కడ చూసి మీకు నేను చెప్పాను. కరెక్టే, గుర్తొచ్చింది. 1 డిపార్ట్మెంట్ పెట్టారా? మంచి పని చేశారు. ఇదేంది ఇది విచిత్రం? ఇదేంది ఇంత విచిత్రమైన మాట చేశారు మీరు. వాళ్ళు మీకు ఖచ్చితంగా ఇస్తారు. హరిద్వార్ దాకా వెళ్ళిపోతారు, ఇల్లు ఫ్యామిలీ అన్నారు. హరిద్వార్ దాకా వెళ్ళిపోతుంటే ఏం చెప్తారు మీరు? మీరు ఫస్ట్కి వచ్చిన అదే అడుగుతారు. సెట్ చేసుకున్నారే. పోలేండి, నాకు తెలిసి మమ్మల్ని 99.99% తీసుకుంటే నన్ను కూడా పెట్టమంటారని చెప్పారు. మరి ఎంత బాగా చెప్పాను. నేను కానీ వారం రోజుల క్రితం ప్రశాంత్ స్వామికి ఫోన్ చేశాను. వారం అక్కడ 4 రోజులు, 3 రోజులు, 4 రోజులు. ప్రశాంత్ స్వామికి ఫోన్ చేసి అలా ఉన్నాం, ఎక్కడ ఉన్నా, ఏం చేస్తున్నా, నేను వైజాగ్లో ఉన్నాను, వైజాగ్ వచ్చానని చెప్పాను. అలాగా మరి డబ్బులు ఇవ్వడానికి ఏం చేస్తానని అడిగారు. అవునండి, నేను 2 సంవత్సరాలు గుడ్డిగా గెంట్లోనే గెంటేస్తాను, తర్వాత ఏం చేయలేకపోతే వస్తానని చెప్పాను. అమ్ముతుకుని వస్తానన్నా కదా, ఇప్పుడు వస్తానండి కదా. వస్తానండి, కొంచెం మా అమ్మగారికి సెట్ అయిన తర్వాత ఇక అంతా కుదిరినప్పుడు వస్తానండి. అప్పుడేమో అలా మీకు నచ్చినప్పుడు చెప్తే నాకు కుదరదు, మీరు వస్తానని చెప్పినప్పుడు నాకు కనీసం 10 రోజులు ముందేనే చెప్తే నాకు అప్పుడు కుదురుతుంది, లేదా నేను చెప్తాను. మీకు సడన్గా రావద్దు, మీకు చెప్పేసాను. కనుక అప్లై చేస్తే చూసుకుంటాను. నేను ఇప్పుడు తర్వాత మీకు చేయండి. లే, ఇక్కడ నేను వైజాగ్ వచ్చిందే పరిస్థితి బాగాలేదండి. ఇప్పుడు నేను అక్కడ మీ ఇంట్లో సెర్చ్ చేసుకున్నాను, నేనేం సెర్చ్ చేసుకోలేదు. ఇప్పుడు నేను ఇవాళ కష్టపడి ప్యాన్ పెట్టాను. ఇప్పుడే సిస్టమ్ రెడీ చేద్దాను, డెస్క్టాప్ నుంచి ఓపెన్ చేశాను. ఇక్కడ సెర్చ్ చేసుకున్నాను, కొంత కాలం అని. ఇప్పుడు నేను అంటే రాలేదు. ఆల్ ది బెస్ట్. నాకు తెలిసి 99% ఇస్తారు. ఆ 0.00001% నిజే ఆ డీల్ చేసేది మనిషి ప్రశాంత్ స్వామి చెబుతారు. ఖచ్చితంగా ప్రశాంత్ స్వామి ఎందుకంటే 100% అది ఆయన వెళ్తుంది, తిరిగి లేకుండా వెళ్తుంది. అప్పుడు మీరు అడగడం మంచిది. ఆయన దేశ విదేశాల్లో ప్రొఫెసర్లు, ఐఏఎస్ ఆఫీసర్లు వాళ్ళందరూ భక్తులు. ఆవిడంత వెళ్ళెత్తా పుట్టింది కాబట్టి ఆవిడ